ਬੀਵੀਆਂ ਤੋਂ ਕਾਬੂ ਪੀਤਾ ਪਤੀ ਵੀ ਕੋ ਪਕੜੇ ਬਿੱਕੂ ਬਿੱਕੂ ਪਕੜੇ ਤੋਂ ਕਾਬੂ ਪੀਤਾ
अष्टमी कक्षाया छात्र अस्मि। अहम् भवतां समक्षे गोवाप्रदेशस्य विषये कतिपयपङ्क्त्या प्रस्तुयामि। गोवाप्रदेशस्य राजधानी पणजी विश्वे अतिप्रसिद्धा अस्ति। अत्र जनाः सङ्गीतप्रिय नृत्यप्रिय च सन्ति। अत्रत्य कृषि उत्सव कार्निवल एक विश्वविख्यात प्रसिद्धा नृत्य उत्सव अस्ति। अत्रत्य आगत्य पर्यटकाः जल क्रीडा कुर्वन्ति तरन्ति च। एकदा तु अत्र गन्तव्यम् अवश्यम्। अहम् अष्टमी कक्षाया छात्रा अस्मि। अहम् भवतां समक्षे गोवा प्रदेशस्य विषये कतिपयया पङ्क्त्या प्रस्तुयामि। भारतस्य पश्चिम दिशाया समुद्रतटे गोवा नामक अतिरमणीयः पर्यटनस्थलः अस्ति। पूरा अस्य नाम गोमान्तकक्षेत्रः आसीत्। अहम् अष्टमी कक्षाया छात्रा अस्मि। भारतस्य पश्चिम दिशाया समुद्रतटे गोवा नामक अतिरमणीय पर्यटनस्थल अस्ति। अस्य पूरा नाम गोमांसकक्षेत्रः अस्ति। अस्य प्रदेशस्य राजधानी पणजी विश्वे अतिप्रसिद्धः अस्ति।